భూతవిజాచాః ఏదే భూమి భారగాః ఏదేషాన్ మవరోధిన బ్రహ్మ సమార్పి అందరూ ముక్కు పట్టుకుని ప్రాణమని చేయండమ్మ. ఓం భోః ఓం భవః ఓం స్వః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యమత్వరేణ్యం బర్ఘాదేవశతి మహేదియోన ప్రచోదయాత్ ఓమా బోధ్యాదిరసప్రతం బ్రహ్మ భోద్భవసురం. అందరూ కూడా మమ అనుకోండమ్మ. ముక్కు వదిలేసి అందరూ మమ అనుకోండి. మమ పాత సమస్త దురదక్షయ ద్వారా శ్రీ పరమేశ్వర పరమేశ్వర ప్రీత్యర్థం शुभे स्वापने मुहूर्ते श्री महाविष्णुराज्ञेय प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीयवरार्थे क्षेत्रभागल्पे वैवस्वदानमन्त्रे कलियुगे प्रथमपादे क्रांसद्वीपे रमणखण्डे पश्चिमाद्रामृगायां पूर्वसङ्कल्पप्रकारेण अस्य यजमान्यस्य रेट्ल गोत्रोद्भवस्य मल्लारेड्डी गारु नामधेयस्य तद्धर्मपत्नी समेतस्य साधना नामधेयस्य पुत्रगानां साकेत नामधेयस्य सा कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य गौतमसुगोत्रोद्भवस्य वेङ्कटेश्वर सर्वनामधेयस्य सह कुटुम्बानां क्षेम श्रव्यायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य गौतमसुगोत्रोद्भवस्य नागराज सर्वनामधेयस्य सह कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य धनंजय गोत्रोद्भवस्य श्रीनिवासराज नामधेयस्य सह कुटुम्बानां क्षेमैश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य मार्कण्डेय गोत्रोद्भवस्य कामेश नामधेयस्य धर्मपत्नी समेतस्य पद्मा नामधेयस्य सह कुटुम्बानां क्षेमस्थैर्यारोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य संड्राळ गोत्रोद्भवस्य सुब्बाराव नामधेयस्य धर्मपत्नी राजराजेश्वरी नामधेयस्य सह कुटुम्बानां क्षेमैश्वर्याभिवृद्ध्यर्थं श्रीवत्स गोत्रोद्भवस्य श्रीनाथ नामधेयस्य नीलम नामधेयस्य सह कुटुम्बानां क्षेमैश्वर्यारोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्मद् देवताभ्यो नमः पर्यो पौडफल गोत्रोद्भवस्य गोविंदराज नामधेयस्य सुजाता नामधेयस्य सह कुटुम्बानां अस्य यजमान्यस्य चिरुगुणाळ गोत्रोद्भवस्य ग्रीष्म गोल्ड नामधेयस्य सह कुटुम्बानां क्षेमैश्वर्यारोग्य ऐश्वर्याभिवृद्ध्यर्थं अस्य यजमान्यस्य गोत्रोद्भवस्य रावणमल गोत्रोद्भवस्य सुभाष चंद्र नामधेयस्य कृष्णप्रिया नामधेयस्य भुविश्रिता नामधेयस्य सह कुटुम्बानां ఒక్కొక్కరు చెప్పండి మా గోత్రనామాలు. నానబాల గోత్రోద్భవस्य వెంకటరెడ్డి నామధేయस्य लक्ष्मी नामधेयस्य सह कुटुम्बानां अस्य यजमान्यस्य द्रोणाल गोत्रोद्भवस्य वेणु नामधेयस्य नलिनी नामधेयस्य सह कुटुम्बानां भारद्वाज गोत्रोद्भवस्य वेंकट सुब्रह्मण्य श्रीधर नामधेयस्य सह कुटुम्बानां अस्य यजमान्यस्य फैडबाल गोत्रोद्भवस्य नितेश नामधेयस्य रश्मिता नामधेयस्य सह कुटुम्बानां देवकुल गोत्रोद्भवस्य हरिकृष्णन नामधेयस्य अलेख्या नामधेयस्य सह कुटुम्बानां आगुनील गोत्रोद्भवस्य नरिन नामधेयस्य नेहा